श्री यति राजाय विवेकानंद सूरये सच्चित् सुख स्वरूपाय स्वामिने तापहारिणे श्री शंकरानंद गुरुपादाम्बुजन्मने सविलास महामोह ग्राह ग्रासैक कर्मणे गतदिने अष्टमश्लोक पर्यन्तं व्याख्यानं संपन्नं इदानीं नवमः श्लोकः तत्प्रेमात्मार्थमन्यत्र नैव मन्यार्थमात्मनि अतस्तत् परमं तेन परमानन्दतात्मनः। पूर्वस्मिन् श्लोके एवमुक्तम् अहं सर्वदा भूयासं मम असत्त्वं कदापि मा भूत् सर्वदा मम सत्त्वमेव भवतु इति परमा प्रीतिः आत्मनि दृश्यते इति पूर्वमुक्तम्। इदानीम् इतरविषयेषु आत्मभिन्नेषु विषयेषु पुत्रादिषु या प्रीतिर्दृश्यते सा प्रीतिः आत्मप्रयुक्ता, आत्मनि तु या प्रीतिर्दृश्यते सा न अन्यप्रयुक्ता इति दर्शयति। तत्र व्याख्याने एवमस्ति ननु मा भूत् स्वरूपासिद्धिः प्रेम्णः परत्वे मानाभावात् विशेषण असिद्धिर्हेतोः इत्याशङ्क्याः तत्प्रेमीति। पूर्वम् एवम् आशङ्का कृता, एकम् अनुमानं दर्शितम् अत्रायं प्रयोगः इति। कथमासीत् तदनुमानम्? आत्मा परमानन्दरूपः परमप्रेमास्पदत्वात् इति अनुमानस्य आकारः। परमप्रेमास्पदत्वम् आत्मनि नास्ति, हेतुः पक्षे नास्ति, अयमेव स्वरूपासिद्धिः इति हेत्वाभासेषु दोषत्वेन गणितः। हेत्वभाववत्पक्षः स्वरूपासिद्धिः इत्युच्यते। तथा च परमप्रीतिविषयत्वम् आत्मनि नास्ति इति आशङ्का आसीत्, सा परिहृता। इदानीम् एवं शङ्कते, अस्तु स्वरूपासिद्धिरूपः दोषः मास्तु, तथापि प्रेम्णः परत्वे मानाभावात् विशेषण असिद्धिः परमप्रीतिविषयत्वात् इति हेतुः प्रदत्तः। प्रीतिविषयत्वं भवतु, तत्र प्रीतौ एकं विशेषणं दत्तं परमत्वमिति, तत् कथं सङ्गच्छति? तदसिद्धम्। आत्मनि दृश्यमानायाः प्रीतेः परमत्वं कथम्? तत्र किं प्रमाणम् इत्याशङ्क्य परिहरति तत्प्रेमीति। अन्यत्र स्व अतिरिक्ते पुत्रादौ यत् प्रेम तद् आत्मार्थं तेषाम् आत्मशेषत्वनिमित्तकमेव न स्वाभाविकम्। गतदिने इदमपि उक्तं, पुत्रादौ यत् प्रेम दृश्यते तद् आत्मप्रयुक्तं। कुतः? मम पुत्रे मम प्रीतिः। यः कश्चन बालः अथवा यः कश्चन शिशुर्भवतु, तस्मिन् तावती प्रीतिर्न दृश्यते, अल्पा प्रीतिस्स्यात्, किन्तु ततो तदपेक्षया अधिका प्रीतिः स्वस्य पुत्रे दृश्यते। कुतः? सः आत्मनः पुत्रः। एञ्च आत्मनः पुत्रः इति आत्मप्रयुक्ता प्रीतिः पुत्रे आत्मनि तथा नास्ति। स्व अतिरिक्ते पुत्रादौ यत् प्रेम तदात्मार्थं तेषाम् आत्मशेषत्वात्, शेषत्वं नाम उपकारकत्वम्, आत्मनः उपकारकत्वं तेषां पुत्रादीनां वर्तते। एवं भृत्ये वा भार्यायां वा अन्यस्मिन् वस्तुनि धने यत्र, किन्तु तत्र स्वाभाविकं प्रेम न भवति इतरेषु,
आत्मनिर्माणं प्रेम अन्यार्थं न आत्मनः अन्यशेषत्वनिमित्तकं न भवति। आत्मनि कुतः प्रीतिः? अहं सर्वदा भवेयमेव इति आत्मनि प्रीतिः कुतो दृश्यते इति विचार्यमाणे अन्यार्थमिति वक्तुं नैव शक्यते, अन्यः अत्र कोऽपि नास्ति। अतः आत्मनः अन्यशेषत्वनिमित्तकम् इदं प्रेम न भवति, किन्तु आत्मत्वनिमित्तकमेव। आत्मनि कुतः प्रीतिः इत्युक्तौ यस्मादयम् आत्मा तस्मादेव प्रीतिः। अन्यत्र उपनिषदि आत्मनस्तु कामाय सर्वं प्रियं भवति इत्युच्यते, न वा अरे सर्वस्य कामाय सर्वं प्रियं भवति, आत्मनस्तु कामाय सर्वं प्रियं भवति इत्युच्यते अस्मिन्नेव अर्थे। अतः निरुपाधिकत्वात् तत् परमं निरतिशयम् आत्मनि यत् प्रेम तन्न अन्योपाधिकं, पुत्रादौ आत्मोपाधिकी प्रीतिः अथवा आत्मोपाधिकं प्रेम स्वस्मिन् आत्मनि तु तत् निरुपाधिकम्, अत्र अन्यः उपाधिर्नास्ति। तेन अत्र आत्मनि दृश्यमानं यत् प्रेम तत् परमम् इत्युच्यते, निरतिशयम्, इतोप्यतिशयिता प्रीतिः कुत्रापि न भवति। अतः परमं प्रेम आत्मनि फलितमाः तेनेति, ते श्लोके तेन परमानन्दतात्मनः, तेन इत्युक्तौ परमप्रीतिविषयत्वात् इति हेतुः, परमानन्दता आत्मनः, आत्मनः परमानन्दता, निरतिशयप्रेमापदत्वेन आत्मनः परमानन्दता निरतिशय सुखस्वरूपत्वं सिद्धम्। आत्मा निरतिशय सुखस्वरूपः, आनन्दस्वरूपः। एतैः सप्तभिः श्लोकैः प्रतिपादितम् अर्थं संक्षिप्य दर्शयति इत्थमिति। दशमे श्लोके एतावता किं कृतम् इति परामृशति। इत्थं सच्चित् परानन्द आत्मा युक्त्या तथाविधं परं ब्रह्म तयोश्चैक्यं श्रुत्यन्तेषूपदिश्यते इति श्लोकः। एतैः सप्तभिः श्लोकैः प्रतिपादितम् अर्थं संक्षिप्य दर्शयति इत्थमिति। पूर्वं यावानर्थः उक्तः तस्यैव संक्षेपः इदानीम् उच्यते। शब्दस्पर्शादय इत्यादिना ज्ञानस्य नित्यत्वं प्रसाद्य यत्पूर्वं वृत्तं तत् स्मारयति। शब्दस्पर्शादयो वेद्याः इत्यादिना ज्ञानस्य नित्यत्वं साधितम्। तस्यैव इयम् आत्मा इति आत्मत्वप्रसाधनेन आत्मनः सच्चिद्रूपत्वं साधितं, परानन्द इत्यादिना च परमानन्दरूपत्वं समर्थितम्। अतः आत्मा महावाक्ये त्वं पदार्थः सच्चिदानन्दरूपः सिद्धः। यदिदं जीवस्य स्वरूपम् एतावता युक्त्या प्रतिपादितम्, अर्थात् सच्चित् आनन्दस्वरूपत्वम्, इदं यद्रूपम् इदमेव त्वं पदार्थः इत्युच्यते। त्वं पदार्थो नाम तत्त्वमस्यादि महावाक्यजन्यसाक्षात्कारः मोक्षस्य साधनम्। साक्षात्कारजनकं तत्त्वमस्यादि वाक्यम्। तत्र तत्त्वमसि वाक्ये द्वौ पदार्थौ स्तः, तत्पदार्थः त्वं पदार्थश्चेति। तत्पदार्थः ब्रह्म, त्वं पदार्थो जीवः। तयोः जीवब्रह्मणोः विशिष्टेन रूपेण ऐक्य असम्भवेऽपि विशेषणपरित्यागेन केवलचैतन्यरूपेण अभेदः तयोः सम्भवति। तस्मिन् अर्थे तम् अर्थम् अभिप्रेत्यैव श्रुतिः तयोः ऐक्यम् उपदिशति। तत्त्वमसि त्वं पदार्थः जीवः, तत्पदार्थ एव ब्रह्मैव इति। एवञ्च तत्त्वमसि वाक्यार्थं प्रथमतः अपेक्षते पदार्थज्ञानं, यतः वाक्यार्थज्ञानं प्रति आदौ पदार्थज्ञानम् अपेक्षितम्। अतः श्रुतिः प्रथमतः पदार्थः कः इति प्रदर्शयति। पदार्थः अत्र त्वं पदार्थः
तस्य ज्ञानार्थम एतावता ग्रंथः प्रवृत्तः त्वं पदार्थः जीवः सच्चिदानंद स्वरूपः इति। ननु उक्तलक्षणस्य आत्मनः युक्तैव अवगतौ उपनिषदां निर्विषयत्वेन अप्रामाण्य प्रसंगः इत्याशंक्याः तथाविधमिति। एवं शंका क्रियते इदं हि वेदान्तशास्त्रम्, अत्र वेदान्तवाक्यमेव प्रतिपाद्ये वस्तुनि प्रमाणं, किन्तु प्रतिपाद्यं वस्तु इह अखण्डं ब्रह्म, तत्र एतावता युक्त्यैव सच्चिदानन्दस्वरूपः जीवः इति प्रतिपादितं। किं वेदान्तशास्त्रे युक्त्या अथवा तर्केण कश्चिदर्थः साध्यते वा? यदि तर्केण साध्यते तर्हि किमर्थम् उपनिषद्वाक्यम् इति शङ्का जायते। तदर्थं वदति तथा विधमिति, तथा तादृग्विधा प्रकारः, विधा इत्यस्य अर्थः प्रकारः, यस्य तत्तथाविधं तत्प्रकारकं सच्चिदानन्दरूपं परं ब्रह्म तत्पदार्थः। तथाविधं ब्रह्म यज्जीवस्य स्वरूपं पूर्वं प्रतिपादितं, ब्रह्मापि तथैव सच्चिदानन्दस्वरूपमेव। तत्कुत्र उक्तं? श्रुत्यन्तेषु। यज्जीवस्य सच्चिदानन्दस्वरूपं तदेव ब्रह्मणः अपि स्वरूपम्, अतः अनयोः ऐक्यम् अवश्यं भवितुमर्हति इति। अनयोः त्वं पदार्थ तत्पदार्थयोः जीवब्रह्मणोः ऐक्यं वेदान्तेषु उपदिश्यते। सच्चिदानन्दस्वरूपं परं ब्रह्म तत्पदार्थः, तयोः त्वं पदार्थ तत्त्वं पदार्थयोः ऐक्यम् अखण्डैकरसत्वञ्च श्रुत्यन्तेषु। ब्रह्म वेदान्तप्रतिपाद्यं, तथैव जीवब्रह्मणोरैक्यमपि वेदान्तप्रतिपाद्यम् इति। एतदुभयं तयोरैक्यम् ऐक्यमित्यस्य अखण्डैकरसत्वम्। अखण्डैकरसत्वं नाम आत्मना भेदाभावः, केवलं चैतन्यस्वरूपम् इति यावत्। तत् श्रुत्यन्तेषु उपदिश्यते। श्रुत्यन्तः वेदान्तः, श्रुतिः वेदः। उपदिश्यते प्रतिपाद्यते, जीवब्रह्मणोरैक्यं श्रुतिप्रतिपाद्यम्। अतः न वेदान्तानां निर्विषयत्वम् इत्यर्थः। युक्त्या किं कृतं? जीवस्य सच्चिदानन्दस्वरूपत्वमुक्तं, तावता सः ब्रह्मणः भिन्नो वा अभिन्नो वा इत्यर्थः नोक्तः। ब्रह्मणः स्वरूपं कीदृशम् इति तु युक्त्या ज्ञातुं नैव शक्यते। अतः ब्रह्म पुनश्च तस्य ब्रह्मणः जीवाभेदः, एतदुभयं वेदान्तप्रतिपाद्यम्। अग्रे एकादशश्लोकः, अभानेन परं प्रेम भानेन विषये स्पृहा अतो भानेऽप्यभातासौ परमानन्दतात्मनः इति वर्तते। आत्मनः परमानन्दरूपत्वम् आक्षिपति अभान इति। आत्मा अर्थात् जीवः परमानन्दरूपः इति एतावता उक्तं, किन्तु तत् कथं सम्भवति इति आक्षेपः। अतः प्रकारान्तरेण विरोधः अत्र आशङ्क्यते। परमानन्दरूपत्वम् अभान इति, अभान इति तस्य विवरणं, परमानन्दरूपत्वं न भासते भासते वा? या इयम् आत्मनः परमानन्दरूपता प्रागुक्ता, सा संसारदशायां भासते न वा? मोक्षे भवतु नाम इदानीं संसारदशायां सा परमानन्दता भासते न वा? अभाने यदि न भासते, न प्रतीयते अप्रतीतौ, न परं प्रेम आत्मनि निरतिशयस्नेहो न स्यात्। विषयसौन्दर्यज्ञानजन्यत्वात् स्नेहस्य भाने प्रतीतौ, अभाने न परं प्रेम।
परमानंद रूपता यदि संसार दशायां आत्मनः न भाति तरी किं स्यात् परम प्रीति विषयत्वं न स्यात्। परम प्रीति विषय आत्मा कुतः परमानंद रूपत्वात् तच्च परम प्रीति विषयत्वं तदैव भवितुम् अर्हति यदि परमानंद रूपत्वं भासेत तन्न भासते चेत् आत्मनि परमा प्रीतिः न स्यात्। विषय सौंदर्य ज्ञान जन्यत्वात् कुतः स्नेह अथवा प्रीति कथं जायते विषय सौंदर्य ज्ञानं भवति इदं सुंदरम इति ज्ञानं यत्र भवति तत्र प्रीतिर् जायते तत्र प्रीतौ जायमानायां प्रीतिं प्रति हेतुर् भवति विषय सौंदर्यं तच्च विषय सौंदर्यं प्रागुक्तरीत्या परमानंद रूपत्वं तच्च संसार दशायां यदि न भाति तर्हि परमा प्रीतिर् न स्यात्। अभाने न परम प्रेम भाने यदि प्रतीतौ यदि परमानंद रूपता संसार दशायां भासते इत्युच्यते तर्हि विषये सुख साधने स्रगादौ तज्जन्य सुखे वा स्पृहा इच्छा न स्यात्। यदि भासते इत्युच्यते तदा किं भवति तर्हि परमानंदता भासते चेत् अल्पः आनन्दः येभ्यः विषयेभ्यः जायते तत्र प्रीतिः कुतो भवति। आत्मनः परमानन्दरूपता वर्तते आत्मा तु स्वस्वरूपं तर्हि अल्प आनन्द कारणीभूते विषये स्रगादौ स्रग्माला तस्य आनन्दजनकं यद्यद्वर्तते अन्यत् सर्वं तत्र कुत्रापि इच्छास्य न स्यात् अथवा तज्जन्ये विषयजन्ये सुखे वा स्पृहा इच्छा न स्यात् यतः परमानन्दरूपता अनेन प्रतीता वर्तते। एवञ्च फलप्राप्तौ सत्यां साधने इच्छा अनुपपत्तेः विषयेण अथवा विषयसंयोगेन यत् सुखं जायते तदपेक्षया महदेव फलं महत्फलं प्राप्तं चेत् तर्हि इतः परम् अल्पे फले साधने इच्छा अल्पफलं प्रति यत् साधनं तत्र इच्छा न जायते। नित्यनिरतिशय आनन्दलाभे सति क्षणिके साधनपारतन्त्र्यादि दोषदूषिते वैषयिके सुखे स्पृहा अयोगाच्च। फलम् आनन्दः तच्च सिद्धं चेत् साधने इच्छा न भवति इति एकमुक्तम्। अन्यदुच्यते यत् फलम् इदानीं लब्धं तत् कीदृशमस्ति नित्यनिरतिशयानन्दलाभे सति। अयम् आनन्दः नित्यः आत्मस्वरूपभूतः आनन्दः नित्यः इतोप्यचैतः आनन्दः कोऽपि नास्ति तर्हि यः क्षणिकः आनन्दः अर्थात् विषयजन्यः आनन्दः पुनश्च साधनपारतन्त्र्यादिदोषदूषिते साधनपरतन्त्रं भवति विषयजन्यं सुखं यतः तत्र विषयः भवेत् अनन्तरं विषयसंयोगार्थं प्रमाणं भवेत् प्रमाणप्रयोग प्रमेयसम्बन्धः स्यात् इति अन्यसापेक्षं भवति तत्सुखं तस्मिन् वैषयिके सुखे स्पृहा अयोगाच्च इच्छा न जायेत। एवञ्च उभयथा दोषः भाने अभाने न परं प्रेम भाने न विषये स्पृहा विषये इच्छा न स्यात्। तस्मात् आनन्दरूपता आत्मनः तस्मात् न आनन्दरूपता आत्मनः उपपन्ना इति प्रकारान्तरस्य अत्र असम्भवात् इति शङ्कते। किञ्च प्रकारान्तरमत्र नास्ति भातीति वा न भातीति वा वक्तव्यम् उभयस्मिन्नपि पक्षे दोषो वर्तते तस्मात् इदम् अनुपपन्नम् इदं नाम आत्मनः परमानन्दरूपत्वम् अनुपपन्नम् तदा परिहरति अत इति श्लोके भानेन विषये स्पृहा इत्युक्त्वा अग्रे अतो भाने प्यभातासौ इति वर्तते तस्य अर्थः यतः भानाभानपक्षयोरुभयोरपि दोषः अस्ति अतः कारणात् उभयस्मिन्नपि पक्षे यस्मात् दोषो वर्तते तस्मादात्मनः असौ परमानन्दता भानेऽपि प्रतीतौ सत्यामपि
अभाता न प्रतीता भवति, भाने भी अभाता, भानम भवति प्रतीतिर जायते तथापि न प्रतीयते, भानम भवति तथापि न भाति। तदा झटिति प्रश्नः भवति कथमिदं संगच्छते, भाति न भाति, भानम भासमानं वस्तु न भासते इत्यस्य कोर्ता इति शंकते, ननु एकस्य युगपद भानाभाने न युज्येते, भानम अभानम इति द्वयम् एकस्य वस्तुनः कथं स्यात् इति आशंक्य, किमिदं अयुक्तत्वं अदृष्टचरत्वं उपपत्तिर्हि तत्त्वं वा। तदा सिद्धांती वदति इदं अयुक्तं युगपत् भानाभाने, युगपत् भानं तदभावश्च, एतत् अयुक्तमिति यद्भवता उच्यते तत्र भवन्तमेव पृच्छामः भवतः कः अभिप्रायः, अदृष्टचरत्वं वा उपपत्तिर्हि तत्त्वं वा। कुत्रापि एवं न भवति, भानं तदभावः एतदुभयम् एकस्मिन्नेव वस्तुनि वर्तते इति कुत्रापि न दृष्टम् इत्यभिप्रायो वा, अथवा उपपत्तिरहितत्वं वा, अत्र उपपत्तिः युक्तिः कापि नास्ति इति वा। नाद्यः इत्याह अध्येतृवर्गेति, न आद्यः, आद्यः पक्षः न युज्यते, कः सः, अदृष्टचरत्वं कुत्रापि न दृश्यते इति यदुक्तं तन्न सङ्गच्छते, लोके एवं दृश्यते, भानेपि अभानं लोके दृश्यते। कुत्र, तत्र दृष्टान्तं दर्शयति अध्येतृवर्गमध्यस्थ पुत्राध्ययनशब्दवत् भानेप्यभानं भानस्य प्रतिबन्धेन युज्यते इत्यस्ति। कथं तत् इति चेत्, अध्येतृवर्गेति अध्येतॄणां वेदपाठकानां वर्गः समूहः, तस्य मध्ये तिष्ठति इति अध्येतृवर्गमध्यस्थः। कश्चन देवदत्तः इति उच्यतां, तस्य पुत्रः वेदाध्ययनं कुर्वन् वर्तते, अन्यैः सह मिलित्वा अध्ययनं करोति, तस्यां दशायां तत्र पिता आगतः, अस्य पुत्रः किं कुर्वन्नस्ति, अन्यैः अध्येतृभिः सह समूहे अध्ययनं कुर्वन् वर्तते, सः अध्येतृवर्गमध्यस्थः, स चासौ पुत्रश्च तथा तस्य अध्ययनम्, अध्येतृवर्गमध्यस्थस्य पुत्रस्य यदध्ययनम् अर्थात् तत्पुत्रकर्तृकं पठनं, तस्य शब्दः ध्वनिः, यथा बहिस्थितस्य पितुः। अत्र प्रश्नः, अध्येतृवर्गमध्यस्थः पुत्रः यदा अधीयानः वर्तते तदा तस्य पुत्रस्य ध्वनिं पिता शृणोति न वा, अथवा पुत्रस्य ध्वनिः पितुः भासते न वा। तदा किं वक्तव्यं, तदा भासमानोपि सामान्यतो न भासते, भासमानोपि सामान्यतः न भासते विशेषतः अयं मत्पुत्रध्वनिरिति। यद्यपि पुत्रस्य ध्वनिम् अयं शृणोति तथापि तदा किं जातं श्रवणकाले इतरेषामपि अध्येतॄणां ध्वनिरपि तत्र वर्तते, तैः सहिततया पुत्रस्य ध्वनिं शृणोति, एवञ्च सामान्यतः शृणोति विशेषतः अयं मत्पुत्रस्य ध्वनिः इति इतर अध्येतृ ध्वनि विविक्ततया स्वपुत्रस्य ध्वनिं न शृणोति, मत्पुत्रध्वनिरिति न शृणोति, तथा आनन्दस्यापि भानेप्यभानं भवति इत्यर्थः। अत्र यथा उभयं विद्यते तथैव प्रकृते आत्मनः परमानन्दत्वं भासते न वा इत्युक्तौ, भासते तथापि न भासते, भासते न भासते उभयं कथम् इति चेत्, प्रागुक्तरीत्या इतरेभ्यः अनात्मभ्यः विविक्ततया केवलः आनन्दः अथवा
केवल आनंद रूपता न भासते, किंतु इतरैः अविविक्तं सत् भासते। तस्मात् इदं अवश्यं अंगीकर्तव्यम्। द्वितीयं प्रत्याह, तत्र पक्षद्वयं कृतं खलु, अदृष्टचरत्वं कारणं वा उपपत्तिरहितत्वम् उच्यते वा इति। उपपत्तिरहितत्वम् इति नास्ति, अत्र उपपत्तिर्वर्तते। भासते न भासते, भासमानस्यापि अभासमानत्वं तत्र युक्तिरस्ति इति वदति। भानस्य इति भानेपि अभानम् इत्येतावत् अत्र त्यनु अत्रापि अनुसंजनीयम्। भानेपि अभानम् इति पूर्ववाक्योस्तम् अग्रेपि सम्बध्यते, तेन भानस्य स्फुरणस्य भानेप्यभानं भानस्य प्रतिबंधेन युज्यते इत्यस्ति। तदा कथम् अन्वयः भवति? भानस्य अर्थात् स्फुरणस्य प्रतीतेः इति यावत् प्रतिबंधेन, भाने कश्चन प्रतिबंधः वर्तते, सः प्रतिबंधः कः इति अग्रे वक्ष्यते। तः वक्ष्यमाणलक्षणेन प्रतिबंधेन भानेपि अभानं, तस्य विवरणं सामान्यतः प्रतीतावपि विशेषाकारेण अप्रतीतिः, तदेव अभानं युज्यते उपपद्यते इत्यर्थः। एतावता किमुक्तं? यदा प्रतिबंधः वर्तते तदा केनचिद् रूपेण भासमानमपि वस्तु विशेषरूपेण न भासते। सर्वत्र एवं भवति इति नोच्यते, प्रतिबंधः अस्ति यत्र तत्र एवं भवति। तदानीं कोसौ प्रतिबंधः इत्यतः कः प्रतिबंधः वर्तते प्रकृते भानेप्यभानम् इत्यत्र? तदा त्रयोदश श्लोकेन वदति, प्रतिबंधोस्ति भातीति व्यवहारार्ह वस्तुनि तन्निरस्य विरुद्धस्य तस्योत्पादनम् उच्यते इति। तत्र प्रतिबंधस्य लक्षणं वदति, अस्ति भातीति व्यवहारार्ह वस्तुनि, अस्ति विद्यते, भाति प्रकाशते, इत्येवं प्रकारं व्यवहारं अर्हतीति अस्ति भातीति व्यवहारार्हम्। अस्ति भातीति व्यवहारार्हं यद्वस्तु तच्च तद्वस्तु, तद्वस्तु चेति तथा तस्मिन् अस्ति भातीति व्यवहारार्ह वस्तुनि, यद्वस्तु अस्ति भाति इति व्यवहारं अर्हति तस्मिन् तं पूर्वोक्तं व्यवहारं अस्ति भाति इति व्यवहारं निरस्य निराकृत्य विरुद्धस्य उत्पादनं, विरुद्धस्य इत्यस्य विवरणं नास्ति न भाति इत्येवं रूपस्य व्यवहारस्य, अस्य अर्थः कः? यद्यपि अस्ति, यद्यपि भाति, सत्ता वा भानं वा तदुभयं तद्वस्तु अर्हति, तथापि नास्ति न भाति इति व्यवहारो भवति। एतत् अस्य व्यवहारस्य यत् कारणम्, अस्ति भाति इति व्यवहारार्ह वस्तुनि नास्ति न भाति इति योऽयं व्यवहारः, अस्य यत् कारणं विरुद्धस्य तस्य नास्ति न भाति इत्येवं रूपस्य व्यवहारस्य उत्पादनं जननं, विरुद्धौ व्यवहारस्य जननं तदेव प्रतिबंधः, तेन प्रतिबंधः कृतः इति खलु उच्यते। प्रतिबंधः कृतः इत्यस्य कोऽर्थः? अस्ति भाति इति व्यवहारार्ह वस्तुनि तद्विरुद्धस्य व्यवहारस्य उत्पादनं कृतम्। इदं विरुद्ध व्यवहारजननमेव प्रतिबंधः इत्युच्यते। उक्तलक्षणस्य प्रतिबंधस्य कारणं दृष्टान्तदाष्टान्तिकयोः क्रमेण दर्शयति। अयं प्रतिबंधः उभयत्र कथं भवति, दृष्टान्ते दाष्टान्तिके च इति दर्शयति। प्रथमतः दृष्टान्ते, तस्य हेतुः समानाभिहारः पुत्रध्वनिश्रुतौ इहानादिरविद्यैव व्यामोहैकनिबन्धनम्।
तस्य हेतुः तस्य इत्युक्तौ दृष्टान्ते उक्तलक्षणस्य प्रतिबन्धस्य कारणं तस्य इति पुत्रध्वनिश्रुतौ पुत्रध्वनिश्रवणलक्षणे दृष्टान्ते पुत्रध्वनिश्रवणमेव दृष्टान्तः तत्र तस्य प्रतिबन्धस्य हेतुः अर्थात् कारणं किं वर्तते समानाभिहारः तस्य विवरणं बहुभिः सह पठनं देवदत्तस्य पुत्रः बहुभिः सह पठन् अस्ति अत एव मम पुत्रस्यायं ध्वनिः इति विशेषः न ज्ञायते अतः बहुभिः सह पठनं सदैव समानाभिहारः तदेव तत्र प्रतिबन्धः यस्मात् सः इतरैः सह पठन् अस्ति तस्मादेव विशेषेण मम पुत्रस्य अयं ध्वनिः इति प्रकाशो न जायते दाष्टान्तिके कथं भवति इति चेत् अत्र तु आत्मनः परमानन्दतायाः भानेतु व्यामो इहानादिरविद्यैव इति वर्तते इह दाष्टान्तिके व्यामोहैकनिबन्धनं व्यामोहानां विपरीतज्ञानानाम् एकनिबन्धनं मुख्यं कारणम् अनादिः उत्पत्तिरहिता अविद्या अत्र कारणं वर्तते भानेप्यभानम् इति यदुक्तं तत्र कारणम् अविद्या अविद्या एव कारणम् अविद्या इत्युच्यताम् अज्ञानम् इत्युच्यताम् अथवा पूर्वं महामोहः इत्युच्यतां तत्सर्वं समानम् सा च अविद्या कीदृशी वर्तते इत्युक्तौ व्यामोहानां सा जननी व्यामोहानां जननी व्यामोहः इत्युक्तौ विपरीतज्ञानं बहुविधानि विपरीतज्ञानानि जनयति सा अविद्या विपरीतज्ञानानाम् एकनिबन्धनं मुख्यं कारणं किं तत् अनादिः अविद्या इयम् अविद्या अनादिः इत्युच्यते अत्र वेदान्तसारः इति यदनेकश्चिदुक्तं तत्रापिदम् आगच्छति अज्ञानशब्देन तत्र निरूपणं कृतम् अज्ञानं तु सदसद्भ्याम् अनिर्वचनीयं भावरूपं ज्ञानविरोधी त्रिगुणात्मकं यत्किञ्चिदिति कथयन्ति इत्युक्तं तत्रापि इदमुक्तम् अज्ञानम् अनादि अस्य उत्पत्तिः नास्ति यतः इतरेषां सर्वेषां पञ्चभूतानाम् अनन्तरम् अन्येषां भौतिकवस्तूनाम् उत्पत्तिः अस्माभिः तत्तत् प्रमाणैर्ज्ञायते किन्तु अविद्यायाः उत्पत्तिः नैव ज्ञायते किञ्च अनुपपन्ना अविद्यायाः उत्पत्तिः अङ्गीकर्तुं नैव शक्यते तस्याः अनादित्वे एव सर्वोपि व्यवहारः अथवा सर्वापि प्रक्रिया निर्वोढुं शक्यते उत्पत्तिरहिता इयम् अविद्या वक्ष्यमाणलक्षणा अस्याः अविद्यायाः स्वरूपम् अग्रिमश्लोकैः वक्ष्यते अतः इयम् अविद्या एव प्रतिबन्धस्य हेतुः एवञ्च अविद्या एव भानेपि अभानस्य आत्मनः परमानन्दतायाः भानेपि यदभानं तत्र कारणम् इयम् अविद्या अस्याः लक्षणम् अग्रे वक्ष्यते अत्र किमपि प्रष्टव्यमस्ति वा अग्रे गच्छामः नास्ति महोदय अस्तु अविद्या कीदृशी इति इतः परं निरूपयति तत्र प्रतिबिम्बवादम् आश्रित्य अविद्यायाः तथा मायायाश्च निरूपणं करोति चिदानन्दमयब्रह्मप्रतिबिम्बसमन्विता तमोरजस्सत्त्वगुणा प्रकृतिर्द्विविधा च सा इति अस्ति श्लोकः तस्यार्थः इदानीं प्रतिबन्धहेतुभूतात्मविद्यां हेतुभूताम् अविद्यां प्रतिपादयितुं तन्मूलभूतां प्रकृतिं व्युत्पादयति चिदानन्देति प्रतिबन्धहेतुः अविद्या इति उक्तम् इयम् अविद्या कीदृशी इति निरूपणार्थं त
तन्मूलभूतां प्रकृतिं व्युत्पादयति बोधयति प्रकृतेः स्वरूपं बोधयति अविद्यायापि मूलभूता प्रकृतिः प्रकृतेर्जन्या इत्यर्थो न किन्तु प्रकृतेरेव कश्चन रूपभेदः भवति अविद्या प्रकृतिर्नाम सा एव मूलप्रकृतिः इत्युच्यते न साङ्ख्याभिमता मूलप्रकृतिरियं किन्तु अविद्या माया इति रूपभेदस्य हेतुभूता प्रकृति चिदानन्दीति यच्चिदानन्दरूपं ब्रह्म तस्य प्रतिबिम्बेन प्रतिच्छायया समन्विता चैतन्यस्य तत्तदुपाधौ प्रतिबिम्बेनैव अन्यः अन्यः पदार्थः लोके व्यवहारविषयो भवति तत्र यत् सच्चिदानन्दस्वरूपं ब्रह्म तस्य प्रतिबिम्बः जायते या प्रकृतिः या अविद्यामाया इति रूपभेदे हेतुभूता प्रकृतिः तस्यां चिदानन्दमयब्रह्म सच्चिदानन्दस्वरूपं ब्रह्म प्रतिबिम्बते प्रतिबिम्बेन प्रतिच्छायया समन्विता तदा प्रकृतिः सा चिदानन्दमयब्रह्म प्रतिबिम्बेन युक्ता भवति कथं सा वर्तते प्रकृतिः तमोरजस्सत्त्वगुणा सत्त्वरजस्तमोगुणा इति यावत् सत्त्वरजस्तमोगुणानां साम्यावस्थाया सा प्रकृतिः एवं लक्षणमुच्यते का नाम प्रकृतिः इत्युक्तौ सत्त्वरजस्तमोगुणानां या साम्यावस्था सा प्रकृतिः तर्हि सृष्टेः प्राक् या साम्यावस्था सा एव प्रकृतिः इत्युच्यते एवञ्च त्रिगुणात्मिका सा प्रकृतिः सा द्विविधा भवति ब्रह्मप्रतिबिम्बयोगेन सा द्विविधा भवति द्विःप्रकारा भवति तत्र चकारः वर्तते श्लोके द्विविधा च सा इति चकारात् वक्षमाणं प्रकारान्तरं सूचयति द्विविधा भवति इत्युच्यते ततः परम् अग्रिमश्लोके यः विषयः वक्षमाणः वर्तते माया अविद्या इति तं सूचयितुं समोरजस्सत्त्वगुणा प्रकृतिर्द्विविधा च सा इति तत्र माया अविद्या अनन्तरं कारणशरीरम् इत्यपि निरूपणं पश्चात् क्रियमाणं वर्तते तदपि मनसि निधाय वदति तत्र षोडशे श्लोके सत्त्वशुद्ध्यविशुद्धिभ्यां मायाविद्ये च ते मते मायाबिम्बो वशीकृत्य तां स्यात् सर्वज्ञ ईश्वरः अविद्यावशगस्त्वन्यः तद्वैचित्र्यादनेकधा सा कारणशरीरं स्यात् प्राज्ञस्तत्राभिमानवान् इति अस्ति सहेतुकं द्वैविध्यमेव दर्शयति सत्त्वेति द्वैविध्यं पुनश्च द्वैविध्ये कारणम् एतदुभयम् अस्मिन् श्लोके दर्शयति षोडशे श्लोके सत्त्वस्य प्रकाशात्मकस्य गुणस्य सत्त्वशुद्ध्यविशुद्धिभ्यां मायाविद्ये च ते मते ते इत्युक्तौ माया अविद्या इति प्रकारद्वयं द्विविधे कथं भवतः माया अविद्या इति भेदः कथं जायते इत्युक्तौ सत्त्वशुद्ध्यविशुद्धिभ्यां सत्त्वशुद्धिः सत्त्वगुणस्य शुद्धौ प्रकृतेः माया इति रूपं सत्त्वशुद्धेर्नास्ति सत्त्वशुद्धिः अस्ति नास्ति इत्यस्य कोऽर्थः प्रागुक्तरीत्या अविद्या अथवा प्रकृतिः त्रिगुणात्मिका त्रिगुणात्मिकायां तस्यां प्रकृतौ गुणानां परस्परम् अभिभवः जायते कदाचित् सत्त्वगुणस्य कदाचित् रजोगुणस्य कदाचित् तमोगुणस्य इत्येवं यदा सत्त्वगुणस्य प्राधान्यं तमोगुणस्य रजोगुणस्य च अभिभवः तदभयं विद्यते तथापि सत्त्वगुणं न मलिनीकरोति रजोगुणो वा तमोगुणो वा
रजोगुणेन तमोगुणेन च सत्वं मलिनीकृतं भवति तादृशं मालिन्यं यदा नास्ति तस्याम् अवस्थायां तस्याः प्रकृतेः माया इति नाम इति सत्त्वशुद्धिः तस्य वर्णनं करोति माया अविद्ये मायेति अविद्ये अविद्येति च मते सम्मते तस्य वर्णनं विशुद्धसत्त्वप्रधाना माया विशुद्धसत्त्वगुणः सत्त्वगुणः रजस्तमोभ्यां रजस्तमो गुणाभ्यां यदा न मलिनीक्रियते तदा माया मलिनसत्त्वप्रधाना अविद्या इत्यर्थः यदा तु सत्त्वगुणः अस्ति तथापि इतरगुणद्वययोगेन सः मलिनः जातः तदा माया तदा अविद्या इत्युच्यते एवञ्च माया अविद्या अनयोः तस्मिन् तस्मिन् ग्रन्थे निरूपणम् अन्यथा अन्यथा क्रियते महान् भेदः नास्ति कश्चन भेदस्तु वर्तते तत्र अन्यत्र ग्रन्थे क्वचित् विक्षेपशक्तिप्रधाना माया आवरणशक्तिप्रधाना अविद्या इत्यपि उच्यते यतः मायायाम् अथवा प्रकृतौ शक्तिद्वयमस्ति आवरणशक्तिः विक्षेपशक्तिश्च यया शक्त्या आवरणं क्रियते स्वरूपस्य तिरोधानं क्रियते सा शक्तिः आवरणशक्तिः यया शक्त्या आवृते वस्तुनि नूतनस्य उत्पत्तिः क्रियते सा विक्षेपशक्तिः आम् महोदय दृश्यते श्रूयते च हा तत्र केनापि कारणेन नेट्वर्क् समस्या इति भाति मध्ये प्रतिबन्धः जातः प्रतिबन्धः इति उक्तं खलु कोऽपि प्रतिबन्धः आगतः अस्तु अनुवर्तयामि अत्र प्रकृतेः द्वैविध्यमुक्तं सत्त्वशुद्ध्यविशुद्धिभ्यां मायाविद्ये च ते मते इति जातम् अनन्तरं मायाबिम्बो वशीकृत्य तां स्यात् सर्वज्ञ ईश्वरः इति वर्तते तत्र प्रकृतेः द्वैविध्यं यदर्थमुक्तं तदिदानीं निरूपयति अर्थात् जीवेश्वरयोः निरूपणार्थमेव प्रकृतिद्वयं निरूपितम् अतः प्रकृतिद्वयनिरूपणानन्तरं कथं जीवः कथम् ईश्वरः एतत् एकस्यैव चैतन्यस्य अयं रूपभेदः कथं भवति इति इतः परं वक्षति तत्र महोदय भवान् विक्षेपशक्तिविषये उक्त नाम तत्र स्थगितं विक्षेपशक्तिः शक्तिद्वयं हि मायायाः विक्षेपावृतिरूपकम् इति उच्यते विक्षेपशक्तिः एतत् किञ्चित् विस्तरेण निरूपणीयं चेत् तत् संक्षेपेणैव निरूपयामि आवरणशक्तिः विक्षेपशक्तिः इति द्वयं वर्तते दृष्टान्तं स्वीकृत्य विचारयामः यदा शुक्तौ इदं रजतम् इति भ्रान्तिर्जायते तस्मिन् स्थले प्रथमतः इयं भ्रान्तिः किमर्थम् उत्पन्ना इति विचार्यमाणे यस्मात् शुक्त्यज्ञानं वर्तते शुक्तेरज्ञानमेव अस्य भ्रान्तिज्ञानस्य उत्पत्तौ कारणं तस्मिन् शुक्त्यज्ञाने विद्यमानम् इदं शक्तिद्वयं प्रथमतः आवरणशक्त्या शक्तिस्वरूपम् आव्रियते अनन्तरं तत्रैव अज्ञाने विद्यमाना विक्षेपशक्तिः सा तस्यां शुक्तौ रजतं विक्षिपति अर्थात् रजतरूपं विवर्तं जनयति अतः इदं रजतम् इति ज्ञानं जायते एवञ्च विक्षेपस्य हेतुभूता शक्तिरेव विक्षेपशक्तिः इत्युच्यते एवञ्च आवरणशक्तिप्रधाना माया विक्षेपशक्तिप्रधाना अविद्या इत्यपि ग्रन्थान्तरेषु निरूपणम् अस्ति अयं ग्रन्थकारः उक्तरीत्या सत्त्वशुद्धिविशुद्धिभ्यां विशुद्धसत्त्वप्रधाना माया मलिनसत्त्वप्रधाना अविद्या इति विभागं करोति उभयमपि सङ्गच्छते एवञ्च जीवेश्वरयोः निरूपणम् इदानीं कर्तव्यम् यदर्थं मायाविद्ययोर्भेदः उक्तः तदिदानीं दर्शयति
मायाबिंब इति मायाबिंबः मायाबिंबो नाम मायायां प्रतिफलितः चिदात्मा चैतन्यस्वरूपः आत्मा ताम मायां वशीकृत्य स्वाधीनीकृत्य वर्तमानः सर्वज्ञः सर्वज्ञत्वादिगुणकः ईश्वरस्य ईश्वरः सर्वज्ञत्वादिगुणकः इति प्रसिद्धम् तस्य ईश्वरस्य स्वरूपं कथं निष्पन्नं कथं चैतन्यस्वरूपः परमात्मा ईश्वरः इत्युच्यते युक्तौ यदा सः चैतन्यस्वरूपः आत्मा मायोपाधिकः भवति मायाशबलितो भवति तदा सः ईश्वरः इत्युच्यते मायायां प्रतिबिम्बितं चैतन्यम् मायायां प्रतिबिम्बितं चैतन्यम् ईश्वरशब्दवाच्यं भवति तत्र ईश्वरस्य अयं विशेषः अयं मायायाः अधीने नास्ति किन्तु अस्य अधीने माया वर्तते अतः तां वशीकृत्य तां मायां वशीकृत्य सर्वज्ञत्वादिः गुणकः ईश्वरो भवति मायायां प्रतिफलितः चिदात्मा तां मायां वशीकृत्य स्वाधीनीकृत्य वर्तमानः सः सर्वज्ञः भवति यतः ज्ञानोत्पत्तौ सत्त्वगुणः कारणं स च सत्त्वगुणः इदानीं शुद्धः वर्तते शुद्धसत्त्वप्रधाना माया तेन ईश्वरस्य सर्वविषयकं ज्ञानमपि जायते जीवानां कुतो न जायते इत्युक्तौ अपि इदानीं कारणम् उक्तं भवति जीवानां यः सत्त्वगुणः सः रजोगुणेन तमोगुणेन च मलिनीकृतः तेन कदाचित् कञ्चित् विषयं सः जानाति न तु सर्वमपि विषयम् इति मायाबिम्बो वशीकृत्य तां मायां वशीकृत्य वर्तमानः यः ईश्वरः सः सर्वज्ञत्वादिगुणकः ईश्वरः स्यात् अग्रिमश्लोके अविद्यावशगस्त्वन्यः इति वर्तते अविद्यावशगस्त्वन्यः तद्वैचित्र्या धनी कथा इति महोदय मम एकः प्रश्नः यत् अत्र यत् प्रतिफलनं उक्तं तत् किं दर्पणे मुखप्रतिबिम्बवत् एवं प्रतिफलनवत् एवमेव अस्ति खलु एवमेव किन्तु अत्र कश्चन भेदोऽपि ज्ञातव्यः तत्र अनेकाः अनुपपत्तयः भवन्ति यदा प्रतिबिम्बः इत्युच्यते रूपवतः द्रव्यस्य रूपवती प्रतिबिम्बः जायते अर्थात् यत्र रूपम् अस्ति तत्र अन्यस्य प्रतिबिम्बः भवति पुनश्च यस्य प्रतिबिम्बः जायते अन्यत्र सोऽपि स्वयं रूपवान् स्यात् अत एव जले सूर्यस्य प्रतिबिम्बः दर्पणे मुखस्य प्रतिबिम्बः इति भवति किन्तु अत्र किमुच्यते तर्हि आत्मनः रूपम् अस्ति वा आत्मा तु निरूपः अशब्दमस्पर्शम् अरूपम् इत्युच्यते श्रुत्या तर्हि रूपहीनस्य चैतन्यस्य आत्मनः प्रतिबिम्बः कथम् इति तु प्रश्नः भवति एवम् अन्ये अनेके प्रश्नाः किन्तु अत्र किं विवक्षितम् इत्युक्तौ कश्चन उपाधिर्भवति येन जीवः ईश्वरः इति भेदो जायते तस्य भेदस्य उपपादनार्थं प्रतिबिम्बवादः स्वीकृतः तावता प्रतिबिम्बः भवति दर्पणापेक्षया यथा मुखं पूर्वं दूरे तिष्ठति अनन्तरं समीपमायाति इत्यादिकं वर्तते तथा तत्सर्वम् अत्र नैव अभिमतम् एतावानेव अंशः अत्र उभयोः समानः भवति यथा क्रीवास्थं मुखम् एव वास्तवं दर्पणे दृश्यमानं मुखं तु कल्पितं तद्वदेव शुद्धं चैतन्यम् एव पारमार्थिकं वास्तवं जीवः ईश्वरः इति यद्रूपद्वयम् एतत्तु कल्पितम् इति एतावति अंशे अत्र दृष्टान्तः दीयते बिम्बभूतं प्रतिबिम्बोदयात् प्राक् यद्बिम्बभूतं वस्तु तदेव पारमार्थिकं प्रतिबिम्बस्तु मिथ्या
तद्वत् केवलं चैतन्यं यदस्ति तदेव पारमार्थिकं जीवः ईश्वरः इति योयं रूपभेदः अयं तु कल्पितः। अस्तु अग्रे गच्छामि। अविद्या इति अविद्यां निरूपयति अविद्यावशकस्त्वन्यः अविद्या निरूपिता अविद्योपाधितः जीवः अविद्यायां प्रतिबिम्बितं चैतन्यं जीवः। किन्तु अयं विशेषः माया ईश्वरस्य अधीने अत्र तथा न अविद्या जीवस्य अधीनेन भवति प्रकृत जीव एव स्वयं अविद्यायाः वशे वर्तते। अतः अविद्यावशकः अविद्यायां प्रतिबिम्बत्वेन स्थितः तत्परतन्त्रः अविद्याधीनः तत्परतन्त्रस्तु चिदात्मा अन्यः जीव स्यात् स च तद्वैचित्र्यात् तस्याः वैचित्र्यात् तस्याः कस्याः अविद्यायाः उपाधिभूतायाः वैचित्र्यात् अविशुद्धितारतम्यात् वैचित्र्यं नाम अविद्यायाम् अशुद्धिर्वर्तते इति पूर्वमुक्तं सा च अशुद्धिः सर्वत्र समाना न भवति क्वचित् अशुद्धिः अधिका क्वचित् न्यूना एवञ्च अशुद्धेः तारतम्यात् जीवः अनेकदा भवति यथा दर्पणे प्रतिबिम्बे जायमाने अनेके दर्पणास्सन्ति चेत् तत्र क्वचित् दर्पणे मालिन्यं न्यूनं वर्तते शुद्धता एव अधिका अस्ति तर्हि तत्र प्रतिबिम्बस्य स्फुटता अन्यस्मिन् दर्पणे मालिन्यम् इतोप्यधिकमस्ति तदानीं तु इतोपि अस्फुटः भवति प्रतिबिम्बः। अत्यन्तं मालिन्ये सति अत्यन्तं स्फुटता न्यूना अत्यन्तम् अस्फुटता भवति इति यथा लोके तद्वदेव इह अविद्यायाः वैचित्र्यात् उपाधिभूतायाः तत्र दर्पणः उपाधिः इति उक्तम् अत्र अविद्या उपाधिः तथा च उपाधेः वैचित्र्यात् अशुद्धितारतम्या अनेकधा तद्वैचित्र्यात् अनेकधा इति अस्ति श्लोके अनेकप्रकारः भवति जीवः देवतिर्यगादिभेदेन देवः तिर्यग्जन्तुः मनुष्यः इत्येवम् अनेको भवति जीवः विविधो भवति इत्यर्थः। यथा मुञ्जा तत्र श्लोकस्य उत्तरार्धं भवति साकारण शरीरं स्यात् इत्यादि तत्र अवतरणिकां रचयति व्याख्यानकारः यथा मुञ्जात् इषीका एवम् आत्मा युक्त्या समुद्धृतः शरीरतृतया धीरैः परं ब्रह्म विजायते इति उत्तरत्र शरीरतृतया विवेचितस्य जीवस्य परब्रह्मत्वं वक्षति तत्र तानि कानि त्रीणि शरीराणि तत्तदुपाधिको वा जीवः किं रूपः भवति इत्याकाङ्क्षायां तत्सर्वं क्रमेण व्युत्पादयति। इतः परं ग्रन्थकारेण किं कर्तव्यमस्ति अग्रे सः वक्ष्यति। अत्र जीवस्य यत् स्वरूपं वर्तते एतत् अनात्मभिः मरणीकृतम् आत्मा आत्मा एव जीवस्य स्वरूपं तदेव ब्रह्मणः स्वरूपं किन्तु यदिदम् आत्मस्वरूपं सच्चिदानन्दस्वरूपम् एतत् केवलं न भासते अन्यैः संसृष्टं सत् भासते तस्मादेव किं जीवस्य पारमार्थिकं रूपम् इति न ज्ञायते। यथा लोकेऽपि कश्चन पुरुषः अत्यन्तं मालिन्ययुक्तश्चेत् वस्तुतः सः सुन्दरोऽपि स्यात् किन्तु यदा सः अत्यन्तं मलिनः वर्तते तस्य स्वरूपं स्फुटतया न ज्ञायते। एवमेव यथा वा अन्यः दृष्टान्तः जलं जले वस्तुतः कोऽपि गन्धः नास्ति केवलं पृथिव्यां गन्धः तथापि पृथिवीसंयोगे सति जलेऽपि गन्धः प्रतीयते तत्र कारणं किं जलं केवलं जलं नास्ति पार्थिवांशः तत्र योजितः। तद्वदेव जीवस्वरूपे अथवा आत्मस्वरूपे अन्यत् अनात्मरूपं बहुधा योजितं वर्तते बहुधा संलग्नम् अस्ति। अतः किं कर्तव्यम् इदानीं यदि आत्मस्वरूपं ज्ञातव्यं
तत्र आत्मनि आरोपितः अंशः निराकरणीयः। आरोपितस्य निराकरणे सति तदा केवलं वस्तु प्रकाशते, अन्यद्वस्तु तत्र संसृष्टम् इत्युक्तं। तत्र वस्तुगत्या संस्पर्शः अथवा सम्बन्धः न भवति, किन्तु केवलं भ्रान्त्या इदं सर्वं। शुक्तौ रजतं प्रतीयते इत्युक्तौ नास्त्येव तत्र रजतम्, केवलं भ्रान्त्या रजतं प्रतीयते। तद्वत् आत्मनि अविद्यया एव अनात्मस्वरूपं सर्वं भासते। अतः किं कर्तव्यम् इति चेत् आरोपितांशः निराकर्तव्यः। तस्मात् सदृष्टान्तं ग्रन्थकारः मुञ्जात् इशीका इव इति वदति। तत्र मुञ्जशब्देन तृणविशेषः उच्यते। अस्माकं प्रान्ते उपनयनादिकाले तस्य तृणस्य उपयोगः क्रियते, तद् मुञ्जमित्युच्यते। तत्र मध्ये विद्यमानः कोमलः भागः इशीका इत्युच्यते। तस्य इशीकाशब्दितस्य कोमलस्य तृणस्य स्वीकारकाले अत्यन्तं जागरूकैर्भाव्यम्, अन्यथा तस्य उद्धरणकाले तद् भग्नं स्यात्। यथा अत्यन्तं जागरूकतया इशीकासंज्ञितस्य तृणस्य मुञ्जात् पृथक्करणं क्रियते, तद्वदेव अत्र अनात्मसमूहे पतितम् आत्मानं जागरूकतया उद्धरेत् आत्मनात्मानम् इत्यस्ति। इदम् अग्रे वक्ष्यति। तदर्थं तर्हि अनात्मनि आत्मनि यद्यदारोपितम् अनात्मजातं तत् किम् इति क्रमेण निरूपयति। यथा मुञ्जादिशीकैवम् आत्मा युक्त्या समुद्धृतः शरीरत्रितया धीरैः परं ब्रह्मैव जायते इति यदग्रे वक्ष्यते। तस्य अर्थं विस्तरेण तत्रैव पश्यामः, झटिति अग्रेव आयाति। उत्तरत्र शरीरत्रितयात् विवेचितस्य, यदा शरीरत्रयात् आत्मा विवेचितः पृथक् कृतः। शरीरत्रयं किम् इत्यपि अग्रे कथयिष्यति, स्थूलशरीरं सूक्ष्मशरीरं कारणशरीरञ्चेति। तेभ्यः पृथक् कृते सति किम् अवशिष्यते? आरोपितांशस्य निराकरणे सति केवलम् अधिष्ठानं तिष्ठति। तच्च अधिष्ठानं किं रूपं? सच्चिदानन्दस्वरूपं, तदेव ब्रह्मणोऽपि स्वरूपं, तस्मात् जीवब्रह्मणो रैक्यम् इति शरीरत्रितया विवेचितस्य जीवस्य परब्रह्मत्वं वक्षति। तत्र तानि कानि त्रीणि शरीराणि? तत्तदुपाधिको वा जीवः? तत्तदुपाधिको वा जीवः? किं रूपः? शरीरत्रयं किं? शरीरत्रययोगेन जीवः कथं संसरति इति निरूपयितुं तत्सर्वं क्रमेण व्युत्पादयति। सा कारणशरीरं स्यात्। सा इत्युक्तौ का? या अविद्या पूर्वोक्ता, सा एव कारणशरीरम्। सा अविद्या कारणशरीरं स्यात्। स्थूलसूक्ष्मशरीरादि कारणभूतं, स्थूलशरीरस्य सूक्ष्मशरीरस्य अनन्तरं तत्प्रयुक्तस्य अन्यस्य सर्वस्यापि निदानं भवति, कारणं भवति इयम् अविद्या। अतः कारणशरीरं प्रकृत्यवस्थाविशेषत्वात् कारणं। प्रकृत्यवस्थाविशेषत्वात् कारणमिति किमर्थमुच्यते विद्या? यतः प्रकृतेरेव कश्चन अयं भेदः। प्रकृतिः कार्याणि जनयति, इयम् अविद्या अपि बहुविधानि कार्याणि जनयति, अतः कारणम्। अनन्तरं शरीरम्, अविद्या शरीरं भवति वा इति चेत् भवति। कथं? शीर्यते, तत्र व्युत्पत्तिं दर्शयति। शीर्यते तत्त्वज्ञानाद् विनश्यति इति शरीरं, शरीरशब्दस्य उत्पत्तिः। शीर्यते इति शरीरं, नश्यति इत्यर्थः। कदा नश्यति? तत्त्वज्ञाने उत्पन्ने सति नश्यति। तत्त्वज्ञाने उत्पन्ने सति इदम् अज्ञानम् अथवा अविद्या नश्यति। अतः अविद्या अपि शरीरम् इत्युच्यते। तत्र कारणशरीरे अभिमानवान् तादात्म्याध्यासेन अहमित्यभिमानवान् जीवः।
अस्याः अविद्यायाः पार्थक्येन यदा आत्मानं जीवः न जानाति तदा इदं आरोपितं इदं मत्स्वरूपं न इदं तु आरोपितं इत्यपि सः न जानाति स्वप्नकाले इव स्वप्नादुत्थितस्य अहं पूर्वम् एवम् आसम् एवं प्रतीतिर्जाता वस्तुगत्या तत्सर्वं नासीदेव इति प्रतिबोधे सति ज्ञानं जायते किन्तु स्वप्नकाले तत्सर्वं सत्यमित्येव प्रतीयते तद्वत् अविद्या यदा वर्तते तेन अथवा तया अविद्यया युक्तः सन् जीवः तदपि स्वात्मनि संयोज्य तत्तदभिमानो अभिमानः भूत्वा तत्र अभिमानं कुर्वन् तस्य विवरणं तादात्म्याध्यासेन तादात्म्येन अविद्याम् आत्मनि अध्यस्य आरोप्य यथा शुक्तौ तादात्म्येन रजतम् अध्यस्य इदं रजतम् इति व्यवहरति तद्वदेव अविद्यां स्वात्मनि अध्यस्य अहम् इत्यभिमानवान् भवति अहम् इति कुतः प्रतीतिर्जायते यतः अविद्या तत्र आत्मनि अध्यस्ता अध्यासं विना न कोऽपि लोकव्यवहारः शास्त्रीयः लौकिकः यः कोऽपि व्यवहारः भवतु सर्वस्यामपि जातायां दशायां जायमानः व्यवहारः अविद्यापूर्वक एव भवति यदा केवलाम् इमाम् अविद्याम् स्वात्मनि अध्यस्यति तदा तस्य जीवस्य प्राज्ञः इति नाम जीवः प्रज्ञा व्युत्पत्तिः अविनाशिस्वरूपानुभवरूपा यस्य सः प्रज्ञः प्रज्ञ एव प्राज्ञः एतन्नामकः स्यादित्यर्थः प्रज्ञा यस्य वर्तते सः प्राज्ञः प्रज्ञः प्रथमतः तस्य कोऽर्थः प्रज्ञा इत्यस्य अविनाशिस्वरूपानुभवरूपा सुषुप्तौ यदात्मनः स्वरूपं तस्मिन् काले स्थूलसूक्ष्म शरीरयोः स्थूलसूक्ष्मप्रपञ्चयोरभावात् केवलः जीवः तिष्ठति तदानीं तस्य यः अनुभवः सः निर्विषयः केवलः अनुभवः घटज्ञानं पटज्ञानम् इति जागृति वा स्वप्ने वा यज्ञानं जायते तादृशं न तत् अतः सुषुप्तिकालीना सा प्रज्ञा इत्युच्यते प्रज्ञा यस्य वर्तते सः प्रज्ञः अनन्तरं स्वार्थे अण् प्रज्ञ एव प्राज्ञः एवञ्च सुषुप्तिकाले केवलाम् अविद्याम् आत्मनि अध्यस्य यत् स्वरूपं जीवस्य निष्पद्यते तदानीं तस्य जीवस्य नाम भवति प्राज्ञ इति इतः परं तैजसः विश्वः इत्यादीनि रूपाण्यपि आयान्ति तत् क्रमेण पश्यामः अद्य स्थापयामः अस्तु महोदय अस्तु नमः श्री शंकरानंद गुरुपादाम्बुजन्मने सविलास महामोहकर्मणे प्रणामः स्वरूपान्ता सा